इति क्षीरेण स्नपयामि। ओम आप्यायस्व समेतते विश्वतः सोमवृष्णियं भवावाजस्य संगते इति क्षीरेण स्नपयामि। ओम तच्चयोरा प्रणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे। ओम शांति शांति शांतिः। सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो ओम शुक्रमसि ज्योतिरसि तेजो चालम्मा तेजोसि देवो वत्सवितोत्पुनात् पच्चित्रेण पवित्रेण सूर्यस्य रश्मिभिः इति आज्येन स्नपयामि। सिन्धवः माद्वीयेन सन्तोषदीः मधुमत्पाद्यवगुम्रजः मधुद्यौरस्तनपिता मधुभागम् अदाभ्यः इति मधुना स्नपयामि। ओम स्वादुर्पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सोहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे अदाभ्यः इति शर्करया स्नपयामि। दांట్లో स्वादुरिन्द्राय सोहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे अदाभ्यः इति शर्करया स्नपयामि। ओम सहस्रशीर्षा पुरुषा सहस्रभूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो ज्यायागुस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वबुधेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विस्मयक्रामतो शासनानसने अभिं पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म युष्म शरद्रविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं जातमग्रतः तेन देवा अयजन्तां साध्यान् तस्माद्यज्ञात् सर्वभूतराज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यां ग्राम्याशये तस्माद्यज्ञात् सर्वभूतः सन्न कोटी शब्द कोटी मक बलि कोटी अकुत ओम या फल मेरिया अपला अपुष्पाया से पुष्पने